ओम ह्री श्री बाबानगर चिंतामणी पाशनातीतंकराय मनोकामना सिद्धी धरणेन्द्र पद्मावती सहिताय नमः. अत श्री जिनसेनाचार्य कृत जिनसहस्रनाम स्तोत्र 10 अध्याय. दिग्वासा वातरशनो निर्घंतेशो निरंबरः निष्किंचनो निराशंशो ज्ञानचक्षुरमुमुः तेजो राशिरनन्तौज ज्ञानाब्धिः शीलसागरः तेजोमयोमित ज्योति ज्योतिमूर्तिर्स्तमोपः जगच्चूडामणिदीप्तः सर्वविघ्नविनायकः कलिघ्नः कर्मशत्रुघ्नो लोकालोकप्रकाशकः अनिन्द्रालुर्तन्द्रालुर्जागरूकः प्रभामयः लक्ष्मीपतिर्जगज्योतिर्धर्मराजः प्रजाहितः मुमुक्षुबन्ध मोक्षज्ञो जिताक्षो जितमन्मतः प्रशान्तरसशैलुषो भैवपेटकनायकः मूलकर्ता किल ज्योतिमलग्नो मूलकारणः आप्तो वागीश्वरश्रेयान् श्रेयसोक्ति निरुक्तवाक् प्रवक्ता वचसामीशो मारजिद्विश्वभाववितः सुतनस्तनु निर्मुक्तः सुगतो हतदुर्नयः शेषः शीतपादब्जो वीतभीरभयङ्करः उत्पन्नदोषो निर्विघ्नो निश्चलो लोकवत्सलः लोकोत्तरो लोकपतिर्लोकचक्षुरपारिधिः धीर धीर बुद्ध सन्मार्ग शुद्ध श्रूणुत पूतवाक् प्रज्ञापारमितः प्राज्ञो यतिर्नियमितेन्द्रियः बद्धन्तो भद्रकृद् भद्रः कल्पवृक्षो वरप्रदः स मन्मूलितकर्मारि कर्मकाष्ठासु शिक्षणिः कर्मण्यः कर्मठः प्राशु हेयादे विचक्षणः अनन्तशक्तिरचेद्यः स्त्रीपुरारी स्त्रीलोचनः त्रिनेत्रस्त्र्यम्बकस्त्रक्षः केवलज्ञानवीक्षणः समन्तभद्रः शान्तारी धर्माचारो दयानिधिः सूक्ष्मदर्शी जितानङ्गः कृपालु धर्मदेशकः शुभं युः सुखसाद्भूतः पुण्यराशिरनामयः धर्मपालो जगत्पालो धर्मसाम्राज्यनायकः इति ದಿಗ್ವಾಸಾದಿ ಶತಂ. ಎಲ್ಲರೂ ಲೈಕ್ ಮಾಡಿ, ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ.